जय जय श्री सीताराम, जय बालाजी महाराज। प्रिय भक्तों, आप सभी को मेरा सादर नमस्कार। प्रिय भक्तों, आज मैं आप सभी को परमवीर श्री बालाजी महाराज का एक सिद्धकारी व चमत्कारी मंत्र बताने जा रहा हूँ, जिसको अगर आप किसी भी समय कोई भी कार्य करते समय दिन में या रात में बिस्तर पर लेटे लेटे या बैठे बैठे ही इस वीडियो के माध्यम से सुनते हैं या इस मंत्र का जप करते हैं या हमारे दिए हुए YouTube channel के माध्यम से इसको सुनते हैं, तो आपके जीवन में चल रही बाधाएं व संकट परेशानियां हमेशा हमेशा के लिए खत्म हो जाएंगी और प्रभु श्री बालाजी महाराज की अद्भुत कृपा आप सभी के ऊपर होगी। तो प्रिय भक्तों, चलिए बिना देर के इस मंत्र को सुनते हैं। लेकिन उससे पहले मैं आप सबसे एक छोटा सा रिक्वेस्ट करता हूं कि अगर आप हमारे इस YouTube channel पर नए हैं तो हमारे इस चैनल को सब्सक्राइब कर लीजिए और कमेंट में जय बालाजी महाराज लिखकर अपनी हाजिरी अवश्य लगाएं। ओम श्री वज्रदेहाय राम भक्ताय वायुपुत्राय नमोस्तुते। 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 ॐ श्रीवज्रदेहाय रामभक्ताय वायुपुत्राय नमोऽस्तु ते। ॐ श्रीवज्रदेहाय रामभक्ताय वायुपुत्राय नमोऽस्तु ते। ॐ श्रीवज्रदेहाय रामभक्ताय वायुपुत्राय नमोऽस्तु ते।